ನೀವು ಕಷ್ಟಗಳಿಂದ ಬಳಲುತ್ತಿದ್ದರೆ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಗುರುರಾಯರು ಪರಿಹರಿಸಬೇಕು ಎಂದರೆ ಈ ಒಂದು ಮಂತ್ರವನ್ನು ಪಠಿಸಿ ರಾಯರೇ ಬಂದು ನಿಮ್ಮ ಎಲ್ಲ ಕಷ್ಟಗಳಿಗೆ ಪರಿಹಾರ ನೀಡುತ್ತಾರೆ ಓಂ ವೆಂಕಟನಾಥಾಯ ಧೀಮಹಿ ತಿನ್ನೋ ರಾಘವೇಂದ್ರಾಯ ಪ್ರಚೋದಯ ङ्कटनाथाय विद्महे तिन्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ पिङ्कटनाथाय विद्महे तिन्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ पिङ्कटनाथाय विद्महे तिन् ण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे तिन्वणपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे तिन् पुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिन्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदयात्

पुत्राय धीमहि तन्नो राघवेन्द्राय ॐ वेङ्कटनाथाय विद्महे धीमहि तन्नो राघवेन्द्राय ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि ॐ वेङ्कटनाथाय विद्महे बिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया उं वेङ्कटनाथाय विद्महे जीवहे तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय जीवहे तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे किम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्राय प्रचोदया ॐ वेङ्कटनाथाय विद्महे किंहणपुत्राय धीमहि प्रचोडया ॐ वेंकटनाथाय विद्महे दिमण्णापुत्राय धीमहि तन्नो राघवेंद्राय प्रचोडया ॐ वेंकटनाथाय विद्महे दिमण्णापुत्राय धीमहि तन्नो राघवेंद्राय प्रचोडया पटनाथाय विद्महे निम्बण्मपुत्राय धीमहि